सोमः अधिपतयरित्यधिपतयः सोमो हेदीनां प्रतिधर्ता प्रतिधर्ता सप्तदशः प्रतिधर्तेति प्रतिधर्ता सप्तदशस्वा सप्तदश इति सप्तदशः स्तोमः सोमः पृथिव्यामिश्रयतु श्रयतु मरुत्वदीयमुक्थम् अव्यथयत् स्तभ्नादु वैरूपं साम प्रतिष्ठित्यै स्वराट् प्रतिष्ठित्या इति प्रतिष्ठित्यै स्वराटिति स्वराट् अस्युदीची दिग्विश्वे ते देवा अधिपतयो वरुणः अधिपतय इत्यधिपतयः वरुणो हेदीनां प्रतिधर्ता प्रतिधर्तैकविगुंशः प्रतिधर्तेति प्रतिधर्ता एकविगुंशस्वा एकविगुंश इत्येकविगुंशः स्तोमः सोमः पृथिव्यामिश्रयतु निष्केवल्यमुग्धमव्यथयत् स्तभ्नादु वैराजगं साम प्रतिष्ठित्या अधिपत्नी प्रतिष्ठित्या इति प्रतिष्ठित्यै अधिपत्न्यसि अधिपत्नीत्यधिपत्नी अधिबृहती दिङ्मरुतः मरुतस्ते ते देवा अधिपतयो बृहस्पतिः अधिपतय इत्यधिपतयः बृहस्पतिर्हेदीनां प्रतिधर्ता तृणवत्रयस्त्रिगुंशौ प्रतिधर्तेति प्रतिधर्ता तृणवत्रयस्त्रिगुंशौ तृणवत्रयस्त्रिगुंशाविति तृणवत्रयस्त्रिगुंशौ सोमौ पृथिव्यामिश्रयतां वैश्वदेवाग्निमारुते उक्थे वैश्वदेवाग्निमारुते इति वैश्वदेव आग्निमारुते उक्थे अव्यथयन्ति उक्थे इत्युक्थे अव्यथयन्ति स्तभ्नीता अव्यथयन्ति इत्यव्यथयन्ति स्तभ्नीता शाक्वररैवते शाक्वररैवते इति शाक्वररैवते सामनी प्रतिष्ठित्यै सामनी इति सामनी प्रतिष्ठित्या अन्तरिक्षाय प्रतिष्ठित्या इति प्रतिष्ठित्यै अन्तरिक्षाय ऋषयस्वा ता प्रथमजा देवेषु प्रथमजा इति प्रथमजाः देवेषु दिवो मात्रया वरिणा प्रथन्तु विधर्ता च विधर्तेति विधर्ता चार
अयम् अयमधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः च ते त्वा सर्वे सर्वे संविधानाः संविधानानागस्य संविधाना इति संविधानाः नागस्य पृष्ठे पृष्ठे सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके यजमानम् यजमानम् च साधयन्तु साधयन्विति साधयन्तु अयम् पुरः पुरो हरिकेशः हरिकेशः सूर्यरश्मिः हरिकेश इति हरिकेशः सूर्यरश्मिस्तस्य सूर्यरश्मिरिति सूर्यरश्मिः तस्य रथकृत्सः रथकृत्सश्च रथकृत्स इति रथकृत्सः च रथौजाः रथौजाश्च रथौजा इति रथौजाः च सेनानिग्रामण्यौ सेनानिग्रामण्यौ पुञ्जिकस्थला सेनानिग्रामण्यामिति सेनानिग्रामण्यौ पुञ्जिकस्थला च पुञ्जिकस्थलेति पुञ्जिकास्थला च कृतस्थला कृतस्थला च कृतस्थलेति कृतस्थला चाप्सरसौ अप्सरसौ यातुधानाः यातुधाना हेतिः यातुधाना इति यातुधानाः हेति रक्षागुंसि रक्षागुंसि प्रहेतिः प्रहेतिरयम् प्रहेतिरिति प्रहेतिः अयम् दक्षिणा दक्षिणा विश्वकर्मा विश्वकर्मा तस्य विश्वकर्मेति विश्वकर्मा तस्य रथस्वनः रथस्वनश्च रथस्वन इति रथस्वनः च रथे चित्रः रथे चित्रश्च रथे चित्र इति रथे चित्रः च सेनानिग्रामण्यौ सेनानिग्रामण्यौ मेनका सेनानिग्रामण्याविति सेनानिग्रामण्यौ मेनका च सहजन्या सहजन्या च सहजन्येति सहजन्या चाप्सरसौ अप्सरसौ दंक्ष्णवः दंक्ष्णवः पशवः पशवो हेतिः हेतिः पौरुषेयः पौरुषेयो वधः वधः प्रहेतिः प्रहेतिरयम् प्रहेतिरिति प्रहेतिः अयम् पश्चात् विश्वव्यचाः विश्वव्यचास्तस्य विश्वव्यचा इति विश्वव्यचाः तस्य रथप्रोदः रथप्रोदश्च रथप्रोद इति रथप्रोदः चासमरथः असमरथश्च असमरथ इत्यसमरथः च सेनानिग्रामण्यौ सेनानिग्रामण्यौ प्रम्लोचन्ति सेनानिग्रामण्यामिति सेनानिग्रामण्यौ प्रम्लोचन्ति च प्रम्लोचन्तीति प्रम्लोचन्ति चानुम्लोचन्ति अनुम्लोचन्ति च अनुम्लोचन्तीत्यनुम्लोचन्ति चाप्सरसौ अप्सरसौ सर्पाः सर्पा हेतिः हेतिर्व्याघ्राः व्याघ्राः प्रहेतिः प्रहेतिरयम्
प्रहेदिरिति प्रहेदिः अयमुत्तराय उत्तरात् संयद्वसुः उत्तरादित्युत्तरात् संयद्वसुस्तस्य संयद्वसुरिति संयद्वसुः तस्य सेनजित् सेनजिच्च सेनजिदिति सेनाजित् च सुषेणः सुषेणश्च सुषेण इति सुसेनः सेनानिग्रामण्यौ विश्वाचीः सेनानिग्रामण्यानि सेनानि ग्रामण्यौ विश्वाची च घृताची घृताची चाप्सरसौ अप्सरसा वापः आपो हेतिः हेतिर्वातः वातः प्रहेतिः प्रहेतिरयम् प्रहेतिरिति प्रहेतिः अयमुपरि उपर्यर्वाग्वसुः अर्वाग्वसुस्तस्य अर्वाग्वसुरित्यर्वाग्वसुः तस्य तार्क्ष्यः तार्क्ष्यश्च चारिष्टनेमिः अरिष्टनेमिश्च अरिष्टनेमिरित्यरिष्टनेमिः च सेनानिग्रामण्यौ सेनानिग्रामण्या उर्वशीः सेनानिग्रामण्याभिति सेनानि ग्रामण्यौ उर्वशी च पूर्वचित्तिः पूर्वचित्तिश्च पूर्वचित्तिरिति पूर्वचित्तिः चाप्सरसौ अप्सरसौ विद्युत् विद्युद्धेतिः विद्युदिति विद्युत् हेतिरवस्फूर्जन् अवस्फूर्जन् प्रहेतिः अवस्फूर्जन्नित्यवस्फूर्जन् प्रहेतिस्तेभ्यः प्रहेतिरिति प्रहेतिः तेभ्यो नमः नमस्ते ते नः नो मृडयन्तु मृडयन्तु ते यं विश्वः विश्वो यः यश्च च नः नो द्वेष्टि द्वेषितं तं वः वो जम्भे जम्भे दधामि दधाम्यायोः आयोस्त्वा त्वा सदने सदने साधयामि साधयाम्यवतः अवतश्छायायां छायायां नमः नमः समुद्राय समुद्राय नमः नमः समुद्रस्य समुद्रस्य चक्षसे चक्षसे परमेष्ठी परमेष्ठी त्वा साधयतु साधयतु दिवः दिवः पृष्ठे पृष्ठे व्यजस्वतीं व्यजस्वतीं प्रधस्वतीं प्रधस्वतीं विभूमतीं विभूमतीं प्रभूमतीं विभूमतीमिति विभूमतीं प्रभूमतीं परिभूमतीं प्रभूमतीमिति प्रभूमतीं परिभूमतीं दिवम् परिभूमतीमिति परिभूमतीं दिवं यच्छ यच्छ दिवम् दिवं दृगुंह दृगुंह दिवं दिवं हिगुंसीः हिगुंसीर्विश्वस्मै विश्वस्मै प्राणाय
प्राणाय पानाय प्राणायेति प्राणाय अपानाय व्यानाय अपानायेत्यपानाय व्यानायोदानाय व्यानायेति विअनाय उदानाय प्रतिष्ठायै उदानायेत्युत अनाय प्रतिष्ठायै चरित्राय प्रतिष्ठायाय प्रतिष्ठायै चरित्राय सूर्यः सूर्यस्ता त्वाहि अभिपातो पादो मह्या मह्या स्वस्य छर्दिषा शन्तमेन तया शन्तमेनेति शन्तमेन तया देवतयाङ्गिरस्वत् ध्रुवा सीदेति सीदा प्रोषदश्वः अश्वो न यवसे अविश्यन् यदा महः संवरणाद्यस्ताद् संवरणादिति संवरणाद् व्यस्तादिति वि अस्ताद् आदस्य अस्य वातः वातो अनुवादी वादि शोचिः शोचिरथ स्मदे व्रजनं कृष्णमस्ति अस्तीत्यस्ति अग्निर्मूर्धा दिवः ककुत्पतिः पतिः पृथिव्या अयमित्ययम् अपागुरेतागुंसि रेतागुंसि जिन्वतीति जिन्वति त्वामग्ने पुष्करादधि अथर्वाणिः निरमन्थता अमन्थरेत्यमन्थता मूर्धो विश्वस्य वाघतः इति वाघतः अयमग्निः अग्निः सहस्रिणो वाजस्य शतिनस्पतिः पतिरिति पतिः मूर्धा कविः रयीणामिति रयीणाम् यज्ञस्य रजसश्च नेता यत्र नियुद्भिः सजसे नियुद्भिरिति नियुद्भिः सजसे शिवाभिरिति शिवाभिः दिवि मूर्धानम् दधिषे सुवर्षामिति सुवः अग्ने चकृषे हव्यवाहमिति हव्यवाहम् अबोध्यग्निः अग्निः समिधा जनानाम् समिधेति समिधा जनानाम् धेनुमिव आयतीमुषासम् आयतीमित्यायतीम् उषासमित्युषासम् यह्वा इव प्रभयाम् भयामुज्जिहानाः
उज्जिहानाः उज्जिहाना इत्युज्जिहानाः प्रभानवः भानवः सिस्रते सिस्रते नागमच्छ अच्छेत्यच्छ अवोजाम कवये कवये मेध्याय मेध्याय वचः वचो वन्दारुः वन्दारु वृषभाय वृषभाय वृष्णे वृष्ण इति वृष्णे गविष्ठिरो नमसा नमसा स्तोमम् स्तोममग्नौ अग्नौ दिवि दिवीव इव रुक्मम् उर्व्यञ्चमश्रेद् अश्रेदित्यश्रेद् धनस्य गोपाः गोपाजनिष्ठा गोपा इति गोपाः अजनिष्ठजागृभिः जागृभिरग्निः अग्निः सुदक्षः सुदक्षः सुविदाय सुदक्ष इति सुदक्षः सुविदाय नव्यसे नव्यस इति नव्यसे घृतप्रतीको बृहता घृतप्रतीक इति घृतप्रतीकः बृहतादि विस्पृशाः दिविस्पृशाः द्युमते दिविस्पृशेति दिविस्पृशाः द्युमद्भि द्युमाति द्युमते विभाति भाति भरतेभ्यः भरतेभ्यः शुचिः शुचिरिति शुचिः त्वामग्ने अग्ने अंगिरसः अंगिरसो गुहा गुहाहितम् हितमनु अन्वविन्दन् अविन्दन् शिश्रियाणम् शिश्रियाणम् वने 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 वनविधि वने वने जायसे जायसे मध्यमानः मध्यमानः सः सहो महत् महत्त्वाम् त्वामाहुः आहुः सहसः सहसस्पुत्रम् पुत्रमङ्गिरः अंगिर इत्यङ्गिरः यज्ञस्य केतुम् केतुम् प्रथमम् प्रथमम् पुरोहितम् पुरोहितमग्निम् पुरोहितमिति पुरोहितम् अग्निर्नरः नरस्त्रिशतस्थे त्रिशतस्थे त्रिशतस्थ इति त्रिशतस्थे समिन्धते इन्धत इति इन्धते इन्द्रेण देवैः देवैः सरथम् सरथम् सः सरथमिति सरथम् स बर्हिषि बर्हिषि सीदत् सीदन्नि होता होता यजथाय यजथाय सुक्रतुः सुक्रतुरिति सुक्रतुः त्वाम् चित्रश्रवस्तमा चित्रश्रवस्तमः वन्दे चित्रश्रवस्तमेति चित्रश्रवः तमा हवन्दे भिक्षु भिक्षु जन्तवः जन्तव इति जन्तवः शोजिष्के शम्भुरुप्रिया शोजिष्केशमिति शोजिः केशम् पुरुप्रियाग्नेः पुरुप्रियेति पुरुप्रिया अग्ने हव्याय हव्याय वोढवे वोढव इति वोढवे सखाय संवह वः संयञ्जम् संयञ्जमिषम् इषग्रस्तोमम् सोमम् चाग्नये अग्नय इत्यग्नये वरिष्ठाय क्षितीनाम् क्षितीनामूर्जः ऊर्जो नप्त्रे नप्त्रे सहस्वते सहस्वत इति सहस्वते सगुं समिते
सगं समिति सं इत्युवसे युवसे वृषन्नग्ने अग्ने विश्वानि विश्वान्यर्यः अर्य एत्या इडस्पदे पदे समिध्यसे इध्यसे सनः नो वसूनि वसून्या आभर भरेति भर एणावः वो अग्निर्नमसा नमसोर्जः ऊर्जो नपातमा आहुवे हुव इति हुवे प्रियं चेतिष्ठमरदिम् अरदिग्स्वद्भरम् स्वद्भरम् विश्वस्य स्वद्भरमिति अध्वरम् विश्वस्य दूतममृतम् अमृतमित्यमृतम् स योजते अरुषो विश्वभोजसा सह विश्वभोजसेति विश्वभोजसा दुद्रवत् स्वाहुत इति आहुतः सुब्रह्मा यज्ञः सुब्रह्मेति सुब्रह्मा यज्ञः सुषमी वसूनाम् सुषमीति सुषमीः वसूनाम् देवगुं राधो जनानामिति जनानाम् उदस्य अस्य शोचिरस्थादाजुह्वानस्य मीढुषः आजुह्वानस्येत्याजुह्वानस्य मीढुष इति मीढुषः उद्धूमासः धूमासो अरुषासः दिविस्पृश इति दिविस्पृशः समग्निम् अग्निमिन्धते नरः नर इति नरः अग्ने वाजस्य गोमतः गोमत ईशानः गोमत इति गोमतः ईशानः सहसो यहो इति यहो अस्मे इत्यस्मे धेहि जातवेदो मही जातवेद इति जातवेदः महिश्रवः श्रव इति श्रवः सरिधानः इधानो वसुष्कविः कविरग्निः अग्निरीडेन्यः ईडेन्यो गिरा गिरेति गिरा अस्मभ्यं पूर्वणीका अस्मभ्यमित्यस्माभ्यं पूर्वणीकदीदिः पूर्वणीकेति पुरोणीका दीदिः दीदिः क्षपो राजन्नुत उदत्मनाग्ने अग्ने वस्तोरुत उदोषसः उषस इत्युषसः तिग्मजम्भ रक्षसः तिग्मजम्भेति तिग्मजम्भ रक्षसोदः दह प्रदी आदेः ते अग्ने धीमहि द्युमन्तम्
द्युमन्तम् देव द्युमन्तमिति द्योमन्तम् देवाजरम् अजरमित्यजरम् यद्धा हस्य स्यादेः ते पनीयसी पनीयसी समित् समिद्धीदयति समिदिति समित् दीदयति द्यवी द्यवीशम् इषग्स्तोतृभ्यः स्तोतृभ्यः स्तोतृभ्य इति स्तोतृभ्यः आभर भरेति भर आदेः ते अग्नेः अग्नर्चा ऋचा हविः हविः शुक्रस्य शुक्रस्य ज्योतिषः ज्योतिषस्पदे पद इति पदे सुश्चन्द्रदस्मा सुश्चन्द्रेति सुचन्द्र दस्म विष्पदे विष्पदे हव्यवाड् हव्यवाड् तुभ्यम् हव्यवाडिति हव्यवाड् तुभ्यम् हूयते हूयिषम् इषग्स्तोतृभ्यः स्तोतृभ्यः स्तोतृभ्य इति स्तोतृभ्यः आभर भरेति भर उभे सुश्चन्द्र उभे इत्युभे सुश्चन्द्र सर्पिषः सुश्चन्द्रेति सुचन्द्र सर्पिषो दर्वीः दर्वीः श्रीणीषे दर्वी इति दर्वीः श्रीणीष आसनी आसनीत्यासनी उतो नः उतो इत्युतो न उत् उत्पुपूर्याः पुपूर्या उक्थेषु उक्थेषु शवसः शवसस्परे पदइषम् इषग्स्तोतृभ्यः स्तोतृभ्यः स्तोतृभ्य इति स्तोतृभ्यः आभर भरेति भर अग्नेतम् तमद्य अद्याश्वम् अश्वन्न न स्तोमैः स्तोमैः क्रतुम् न भद्रम् भद्रगम् हृदि स्पृशम् हृदि स्पृशमिति हृदि स्पृशम् हृद्यामादे तोहैः ओहैरित्योहैः अधाहि ह्यग्नेः अग्ने कृतोः क्रतोर्भद्रस्य भद्रस्य दक्षस्य दक्षस्य साधोः साधोरिति साधोः रथीरथस्य ऋतस्य बृहदः बृहदो बभूथ बभूथेति बभूथ आभिष्टेः ते अद्य अद्य गीर्भिः गीर्भिर्गृणन्तः गृणन्तोऽग्ने अग्ने दाशेम दाशेमेति दाशेम प्रदेः ते दिवः दिवो न स्तनयन्ति स्तनयन्ति शुष्माः शुष्मा इति शुष्माः एभिर्नः नो अर्कैः अर्कैर्भवानः नो अर्वान् सुवः सुवर्ण न ज्योतिः ज्योतिरिति ज्योतिः अग्ने विश्वेभिः विश्वेभिः सुमनाः सुमना अनेकैः सुमना इति सुमनाः अनेकैरित्यनेकैः अग्निगं होतारम् होतारम् मन्ये मन्ये दास्वन्तम्
दासन्तं वसोः वसोः सूनुगुं सहसः सहसो जातवेदसम् जातवेदसमिति जातवेदसम् विप्रन्न न जातवेदसम् जातवेदसमिति जातवेदसम् य ऊर्ध्वयाः ऊर्ध्वयाः स्वध्वरः स्वध्वरो देवः स्वध्वर इति सो अध्वरः देवो देवाच्या कृपा कृपेति कृपा घृतस्य विभ्राष्टिम् विभ्राष्टिमनो विभ्राष्टिमिति विभ्राष्टिम् अनुशुक्रशोदिषः शुक्रशोदिष आजुह्वानस्य शुक्रशोदिष इति शुक्रशोदिषः आजुह्वानस्य सर्पिषः आजुह्वानस्येत्याजुह्वानस्य सर्पिष इति सर्पिषः अग्ने त्वन्नः नो अन्तमः अन्तम इत्यन्तमः उत त्राता शिवः शिवो भव वरोध्यः वरोध्य इति वरोध्यः संवायान् त्वा शोजिष्ठ दीदिवः दीदिव इति दीदिवः नूनमीमहे ईमहे सखिभ्यः सखिभ्य इति सखिभ्यः वसुरग्निः अग्निर्वसुश्रवाः वसुश्रवा इति वसुश्रवाः अच्छा नक्षे नक्षिद्युमत्तमः द्युमत्तमो रयिम् द्युमत्तम इति द्युमत्तमः रयिन्दाः